पत्योन्वदशकं प्रीत्यादैत्यस्तवतनुमः दे प्रेक्षणात् सर्वथापि तामाराध्यन् अचितरचयन् अञ्जलिं सञ्जगात मत्तत् किं ते समभिलक्षितं विप्रसूनो वद त्वं व्यक्तं भक्तं भवनमवनीं वापि सर्वं प्रसाद्ये तामक्षीणां बलिकिरम् उपाकर्ण्यकारुण्यपूर्णोऽपि अस्योत्सेकं चुमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमिताम् प्रातयामासी तत्व सर्व देहीत निगदिते कस्य हास्यम न वास्यात् विश्वेशम माम त्रिपद मिह किमी आचसे बाली चस्व सर्वां भूमि वृणु किम किम मुनेति आलपत्वां सदुभ्रियन सदृभ्यन यस्मा yes, maad... यस्माद्दर्पात् तृपत्परिपूर्ति अक्षमक्षेपक्षेपवादान् बन्धं शासावगमत् अततर् होपि गाढोपशान्त्यै पादत्रय्यायदि न मुदितो विष्टपै नापि दुष्ट्येद् इति उक्तेऽस्मिन् वरद भवते धादुकामेततोऽयं दैत्याचार्यस्तव खलु परीक्षा परीक्षार्दिनप्रेरणार्थं मातेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्याम स्थिरमिति वदन काव्यक्षक तो भी दैत्य विंध्यावल्या निज दैतया दत्तपाद्याय दुप्यम चित्रम चित्रम सकलम अपि स प्रापयत तो यूर्व निस्संदेहम दिदिकुलपदौ त्वयि अक्षे अक्षेषणार्पणं त यातं वाने मुमुचुरुषय सामरा पुष्पवर्षं दिव्यं रूपं तव च दधितं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृदधवती कृत्य विश्वाण्डभाण्डं त्वत्पादाग्रं निजपदगदं पुण्डरिगोद्भवोऽसौ कुण्डीदोयैर् असिचत् अपुनादि अज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते केचरै उत्स् उत्सवेस्मिन् बेरीं निघ्नन् भुवनमचरत् जा भवान् भक्तिशाली तावद् दैत्यः स्तवमनि भर्दुरारब्धयुद्धाः देवो कालात्मायं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैरि बलिगिरा तेत तातालमापुः पाशैर्बन् बत्तं पदकपतिना दैत्यमुच्चैरवादीः तार्तीकं दिशमं पदं किन्द त पादं मूर्णी प्रणय भगवन् इत्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुभगतो मानयन् अस्तवीत्वाम् दर्भोचित्यै विखितमखिलं दैत्यसिन्धोसि पुण्यैर् लोकस्ते अस्तु त्रिदिव विजयी वासवं वासवत् मत्सायुज्यं भज बज, भज च पुनरिति अन्वगृह्णा बलितं बलिं तं विप्रैसन्दानितमकवर